स्वागत झालं पुढे खुर्च्या मारायला. ल। ल। त्यति नै पहिलो धेरै बेर चाहियो। हरि मङ्गलं लक्ष्मण भ्राता मङ्गलं जानकी वर मङ्गलं सुन्दरो रामो मङ्गलं हनुमत्प्रिय मङ्गलं परमानन्दो मङ्गलं परमेश्वर मङ्गलं श्री पद्मनाभो मङ्गलं पद्मलोचन। दियोको पूजा गर्नलाई बस्नु। अब हजुरहरूले पनि यसो पूजा गर्नु दियोमा। ओम नमस्तुनन्ताय सहस्रमूर्तये सहस्रपादा शिशिरोरुवाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः। ओम शुभं भवतु कल्याणम् आरोग्यं धनसम्पद मम बुद्धि प्रकाशाय दीपज्योति नमस्तुते। कर्मसाक्षिणे दीपना। ओम कलशस्य मुखे विष्णु कण्ठे रुद्र समाश्रिता मूले तस्य स्थितो ब्रह्मा मध्ये मातृगणा स्मृता कुचौ तु सागरा सर्वे सप्तदीपा वसुन्धरा ऋग्वेद यजुर्वेद सामवेद अथर्वण अङ्गैश्च सहितां सर्वे कलशं तु समाश्रिताः। ओम अवा मध्ये स्थिता देवा सर्वमप्तु प्रतिष्ठितं ब्रह्मणस्य करे न्यस्ता शिवापो भवन्तु मे। लक्ष्मी वर्षन्ति पुष्येषु लक्ष्मी वर्षन्ति पुष्करे लक्ष्मी वर्षन्ति गोष्ठेषु सोमनस्यं ददातु मे। अक्षयं चास्मे पुण्यं शान्ति उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वर पादपङ्कजम्। ॐ गं गणपतये नमः। ॐ आसनं जलं पुष्पं चन्दनं नमस्कारं समर्पयामि। अब शिवजीको एउटा स्तोत्र छ आज शिवरात्रि। ॐ कर्पूर गौरं करुणावतारं संसार सारं भुजगेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सहितां नमामि। मङ्गलं भगवान् शम्भु मङ्गलं वृषभध्वज मङ्गलं पार्वतीनाथो मङ्गलाय तनोहर। सर्वमङ्गले माङ्गल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायण नमस्तुते। आसनं जलं पुष्पं चन्दनं नमस्कारं समर्पयामि। संसार सारं भुजगेन्द्रहारं सदा वसन्तं हृदयरविन्दे भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धु च सखा त्वमेव त्वमेव विद्या धर्मणं त्वमेव त्वमेव सर्वं मम देव देव। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः। उपनयति मङ्गलम सकल जगत् मङ्गलालय श्रीमान् दिनकर किरण नवोदित नवनिलीन निवेशण कृष्ण। काले वर्षन्तु पर्जन्य पृथिवी सस्यशालिनी देशोऽयं शोभरहितु ब्राह्मणा सन्तु निर्भया अपुत्रा पुत्रिणा सन्तु पुत्रिणा सन्तु पौत्रिणा निधना सदना सन्तु।